अलसः गर्दभः। एकदा एकः वणिक् एकस्मिन् लघुग्रामे निवसति स्म। सः एकं गर्दभं पालयति स्म। सः वणिक् अतीव सहिष्णुः दयालुश्च स्वामी आसीत्, किन्तु गर्दभः अतीव अलसः आसीत्। सः विक्रयणसामग्रीं गर्दभस्य पृष्ठे स्थापयित्वा क्रयविक्रयणार्थं ग्रामान्तरं गच्छति स्म। एकदा सः गर्दभस्य पृष्ठे लवणं स्थापयित्वा नगरं प्रति प्रस्थितवान्। तस्य मार्गे एकः प्रवाहः आसीत्। मार्गे गच्छन् सः गर्दभः संसृत्वा प्रवाहे पतितवान्। लवणं जले द्रवितम् आसीत्, तेन तस्य भारः न्यूनीभूतः। भारस्य न्यूनीकरणाय सुलभः उपायः लब्धः इति गर्दभः अमोदत। परदिनेपि तस्य स्वामी तस्य पृष्ठे लवणमेव आरोपितवान्। प्राप्तेन नवीनोपायेन सः स्वभारं न्यूनीकृतवान्। स्वामिना तस्य योजना अवगता। सः तं शिक्षयितुं निश्चितवान्। परेत्युः सः तूलेन भरितम् एकं बृहत् पुटं तस्य पृष्ठे स्थापितवान्। गर्दभः पुनः पूर्वतनम् उपायम् एवमेव अनुसृतवान्। जलेन सिक्तस्य तूलस्य भारः द्विगुणीभूतः। तदनन्तरं गर्दभः तम् उपायं निष्फलं ज्ञात्वा त्यक्तवान्, अलसत्वं च निगृहीतवान्। शिक्षा: आलस्यं हि मनुष्याणां शरीरस्थो महान् रिपुः। नास्त्युद्यमसमो बन्धुः कृत्वायं नावसीदति।